नेत्राजम्यः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मत्सोदराय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संगर्धनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः विवक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तो भद्रविधाचाः यदेवं बालकाः यदे श्यामविरजनं ब्रह्मकर्मसमारभेति ॐ भोः ॐ भवः ॐ शिवः ॐ महः वन्दनः वन्दवः ॐ सत्यं मूढस्य वज्रवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा पूज्यतिरसमृतं ब्रह्मपूर्वस्रं श्रीभगवदाग्नेय भगवत्श्रीचतुर्शुभे शोभने द्वितीयमुहूर्ते श्रीमहाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे वर्तमानं व्यावहारिकं चान्द्रमाणेन श्रीशुभकृतनाम संवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं विशेषं तिष्ठायाम् अस्यां शुभदते यजमानस्य गोत्रस्य नामस्य अरिशट्लगोत्रस्य प्रवीण कुमार नामस्य रानी दुर्गादेवी नामस्य केतन वेंकट रामसाई नामस्य कीर्ति नामस्य सहकुटुम्बानां सुपर्णसुगोत्रस्य वीरवेंकटराजेश्वरी नामस्य जन्मदिनसमये पोचम्मदेवतानुग्रहकटाक्षसिद्धिरस्तु शिवगोत्रस्य शैलजानाम्यस्य जन्मदिनसमये पोचम्मदेवता अनुग्रहकटाक्षसिद्धिरस्तु नागगोत्रस्य रुचितानाम्यस्य जन्मदिनसमये पोचम्मदेवतानुग्रहकटाक्षसिद्धिरस्तु श्रीभगवदाग्नेय गौतमसुगोत्रस्य गोपालाचार्यनाम्यस्य सत्यवतीनाम्यस्य यामिनीनाम्यस्य धामिनीनाम्यस्य सहकुटुम्बानां गौतमसुगोत्रस्य मणिरामाचार्यनाम्यस्य लक्ष्मीनरसिंहनाम्यस्य सहकुटुम्बानां गौतमसुगोत्रस्य कृष्णमाचार्यनाम्यस्य सूर्यवाणीनाम्यस्य ऐश्वर्यानाम्यस्य हेमन्तनाम्यस्य सहकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीपनाम्यस्य कल्याणीनाम्यस्य अक्षतलक्ष्मीनाम्यस्य रचितानाम्यस्य सहकुटुम्बानां सुपर्णसुगोत्रस्य चन्द्रमूर्तिनाम्यस्य वैशालीनां सहकुटुम्बानां चरुकुनोलगोत्रस्य महिपाल रेड्डी मंजुरानाम्यस्य यशवंत रेड्डी कवितानाम्यस्य सहकुटुम्बानां नागर्लगोत्रस्य वेंकटरमणनाम्यस्य लक्ष्मीनां सहकुटुम्बानां गौतमसुगोत्रस्य वंशीकृष्णानाम्यस्य हिमजानां सहकुटुम्बानां वैद्यमहाराजगोत्रस्य विजयकुमारनाम्यस्य कल्याणीनाम्यस्य विष्णुवर्णिकानाम्यस्य युवन सूर्यनाम्यस्य सहकुटुम्बानां विपरीतगोत्रस्य विकासनाम्यस्य पावननाम्यस्य लक्ष्मीश्रीनाम्यस्य वैभवनाम्यस्य सहकुटुम्बानां अक्षतरगोत्रस्य भानुशंकर नायडुनाम्यस्य अनिता नायडुनाम्यस्य रवि आनन्दनाम्यस्य अनिता नायडुनां सहकुटुम्बानां पैडिपालगोत्रस्य बाबूरावनाम्यस्य शिवकुमारनाम्यस्य कृष्णकरणनाम्यस्य सहकुटुम्बानां पैडिपालगोत्रस्य विनयगार्तिनाम्यस्य दीप्तिमालिनाम्यस्य प्रियानाम्यस्य रोहितानां सहकुटुम्बानां जगदाभरणगोत्रस्य वेंकटरमणमूर्तिनाम्यस्य शरणानाम्यस्य फल्गुनां सहकुटुम्बानां रामानुजगोत्रस्य संदीपनाम्यस्य श्रावणनाम्यस्य श्रियान्सैनं सहकुटुम्बानां शिवगोत्रस्य शंकरराजनाम्यस्य शैलजानाम्यस्य ओंकारनाम्यस्य शिवाजिनं सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररामनाम्यस्य सत्यवतीनाम्यस्य लोकेशनाम्यस्य नन्दितानाम्यस्य गुरुचरणनाम्यस्य मिहिरानाम्यस्य किशोरनाम्यस्य श्रीलातानाम्यस्य निखिलानाम्यस्य लिखितानाम्यस्य गान्धीनाम्यस्य नीतुनाम्यस्य निधीश्रीनं सहकुटुम्बानां आद्रेशगोत्रस्य सूर्यनारायणमूर्तिनाम्यस्य करणश्रीनं सहकुटुम्बानां तिलकरगोत्रस्य पवनकुमारनाम्यस्य पद्मावती ग्रहणमेनं सान्मेनं सहकुटुम्बानां दक्षिणमहामुनिगोत्रस्य शंकरनाम्यस्य लक्ष्मीदेवीनाम्यस्य मनोहरनाम्यस्य पार्वतीजानाम्यस्य मिहिरानाम्यस्य गौतमनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतरावनाम्यस्य सुवर्णनं संहितानां चरितानां सहकुटुम्बानां वातुरसगोत्रस्य साम्बाशिवतीपट्नं शैलजानां श्राव्यानां श्रुतिनां प्रभादेवीनं सहकुटुम्बानां चन्द्रकुलगोत्रस्य सन्तोषकुमारनाम्यस्य रजितानाम्यस्य वेङ्कटम्मानाम्यस्य पद्मावतीनाम्यस्य वासन्तीनाम्यस्य बालमहेश्वरनाम्यस्य सहकुटुम्बानां आत्रेयसुगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिनां सत्यबालसुन्दरनाम्यस्य वेङ्कटसूर्य अच्युतरामसुब्बारावनाम्यस्य लीलाहरिज्ञानं सहकुटुम्बानां पालकुलगोत्रस्य
వెంకటరమణారెడ్డి శ్రీదేవినం సాయి మనస్వినం సాయి మనోకరణం సహకుటుంబానం సాంఖ్యాన శివద్రస్య శ్రీచరణందిశ విజయలక్ష్మీనందిశ శ్రీకాంతరాందిశ అనూషానందిశ వర్ణికానం శ్రీనాథనం శ్రవంతినం సహస్రం సహకుటుంబానం కశ్యపత్రస్య ముఖేష్ జయసింగందిశ సోనినందిశ వికాసనందిశ అభిషేకం సహకుటుంబానం పశుపనిలగోత్రస్య శివప్రసాదనందిశ స్వాతినందిశ సౌర్యతేజానంద సుబారానందిశ వెంకటరమణానందిశ సహకుటుంబానం భారద్వాజగోత్రస్య ఫణిరామనం శేషునంద వెంకట శ్రీకాంతం సహకుటుంబనం విధనుకులగోత్రస్య గాంధీనందిశ నీతునంది నిధిశ్వరం సహకుటుంబానం కౌండిన్యగోత్రస్య కనకరాజునందిశ సీతానాం శ్రీకృష్ణం సారక్షిధనం సహకుటుంబం నెల్లూరుగోత్రస్య రవీంద్రనాథ్ రెడ్డి సుభాష్ నిహారికారెడ్డి కార్తీకరెడ్డి రామసుబ్బాయి నాగలక్ష్మణం సహకుటుంబానం పశుపనిగోత్రస్య అశోక్ కుమారం శారదనం హరీషం విక్టోరియానం దియాన సీతానం సహకుటుంబానం పురుగునగోత్రస్య కోటేశ్వరరావునందిశ శేషకుమార్ వెంకటసాయం మర్షిదానం సహకుటుంబానం గౌతమగోత్రస్య ఫణి కుమారాం సౌజన్యనంద వెంకటనాగరితేశం సహకుటుంబం సూర్యకులగోత్రస్య రాజేంద్రనందిశ సురేఖానందిశ శివరామకృష్ణ శృతినంత బాలాదిశం కళాపతినం సహకుటుంబం నిర్మయగోత్రస్య వీర వెంకట సత్యనారాయణ మరమనందిశ పారిణందిశ చందన్వర్మానందిశ లక్ష్మీ శృతినం ఏనం ఋషీనం సహకుటుంబానం వశిష్ఠగోత్రస్య వెంకట సోమరాజనందిశ శిల్పానం దియానం అర్జునం సహకుటుంబానం రాజనందగోత్రస్య శ్రీకళ్యాణందిశ సుధారాణం శ్రీలక్ష్మణం సహకుటుంబం జనాందగోత్రస్య అశ్విన్ రెడ్డందిశ పావనందిశ ఏండెట్టందిశ రియాన్శ్రెడ్డం సహకుటుంబానం నాగరగోత్రస్య శ్రీనివాసమూర్తిన శ్రీధనం శ్రీ సంమిశ్ర హర్షిత శ్రీధనందిశ సహకుటుంబానం యుగట్లగోత్రస్య దయానంద్యాదనందిశ వరలక్ష్మీనందిశ వాణిజ్యనందనందిశ నాగరాజ్యాదనందిశ సహకుటుంబానం పశుకులగోత్రస్య విశ్వనాథనందిశ స్వరూపానందిశ ప్రేమనందిశ స్వప్నానందిశ నాగచంద్రనందిశ నితిన్ సహకుటుంబం చంద్రబాలగోత్రస్య హరిప్రసాద్ రెడ్డందిశ జ్యోతినందిశ జితేంద్ర ప్రసాద్ రెడ్డందిశ వినయ్ ప్రసాద్ రెడ్డం సహకుటుంబం పరశురామ గోత్రస్య జయకుమారం లతాదేవం తారకరణం అయ్యన్నం సహకుటుంబం గార్గే గోత్రస్య సంధ్యానం నవీనంత భాస్కరం సహకుటుంబం కౌండిని గోత్రస్య ధనచక్రం గౌడందిశ రాజేశ్వరణందిశ హర్షవర్ధన్ గౌడం సహకుటుంబం కుమ్నాల గోత్రస్య అచ్యుత రెడ్డందిశ పద్మానందిశ రాజేష్ రెడ్డినంత నమ్రతనం సహకుటుంబానం నాగేంద్ర మహాజ్యోతిష రమేష్ కుమార్ రందిశ మహేశన్ దేంకాన్ జీర్ణన్ ద్రోణం గౌతమ్ కుమార్ సహకుటుంబానం కోనాల గోత్రస్య దుర్గా ప్రసాదనందిశ శివలక్ష్మీనందిశ యశ్వంత్ వెంకట్ సాయి కుమార్ రందిశ శ్యామిక గౌరీప్రణం సహకుటుంబం స్వర్ణ గోత్రస్య అగ్నిమిత్ర శృతినందిశ ఆరోష్టాందిశ జ్ఞానేశ్వరం రక్తమాలం సహకుటుంబానం కౌండిని గోత్రస్య శ్రీనివాసరాజునందిశ కృష్ణకుమారినందిశ హృషికేశాందిశ అభిజ్ఞాన నవీన శ్రీనందిశ సహకుటుంబానం మధునాల గోత్రస్య హరీష్ రెడ్డందిశ శ్రవంతినందిశ మన్విత్ రెడ్డందిశ సహకుటుంబానం మధుగుణాల గోత్రస్య సుధాకర్ రెడ్డందిశ స్వరూపరణందిశ సహకుటుంబానం బలిచెట్ల గోత్రస్య వెంకటేశ్వరందిశ లక్ష్మీనందిశ వెంకట సాయి చైతన్యానంద సహకుటుంబానం వేగగోత్రస్య కుమారబాబునంది ప్రశాంతినంది యదురత్ కుమార్ రందిశ వెంకటరమణానంద ఆనందమ్మనం సహకుటుంబానం పైడిపాల గోత్రస్య మరేంద్ర రెడ్డంశ లింగారెడ్డందిశ వసుమతినందిశ విజయ భాస్కరణ మైత్రి ధన్యుడు మందిరెడ్డం సహకుటుంబానం వైరాల గోత్రస్య మాధవనం సహకుటుంబం రేచండ గోత్రస్య రాఘవేశ్వరరావు నందిశ రమాదేవనందిశ రవికృష్ణ జయాదేవనం సహకుటుంబం రేచండ గోత్రస్య ధన్వి నాగసాయిశ్వరం సహకుటుంబనం పవని శుక్ల గోత్రస్య వేణుమాధవనందిశ మోహేశ్వరం నిజసాయిశ్వరం జయసాయిశ్వరం సహకుటుంబానం कौंडिन्यगोत्रस्य प्रदीपनंदिस्य पद्मावतीनंदिस्य वासंतीनंदिस्य बालमहेशं सहकुटुम्बानं अक्षिन्द्रगोत्रस्य भिक्षपदन दत्तमानं शान्तकुमारं साईकुमारं स्वाधीनं सहकुटुम्बानं अपोनसगोत्रस्य वंशीक्षणमोदनं सहकुटुम्बानं वैद्यपति महाराष्ट्रगोत्रस्य विजयकुमारस्य कल्याणिनंदिस्य विष्णुवर्णिकर जीवन सूर्यानं सहकुटुम्बानं भक्षधरगोत्रस्य बालशंकरनयनंदिस्य अनितानंद रवियानंद मनीषनयनं सहकुटुम्बानं विपलगोत्रस्य नागमित्र संदीपनंदिस्य मोनिकानंदिस्य ज्ञानजितेन्द्रानंदिस्य वेंकटरामं शरवणं श्यामनं सहकुटुम्बानं बैरिबालगोत्रस्य बाबुरं शिवकुमारं कृष्णकिरणं विजयगारं दीप्तिमादनं चित्यानं गोविन्दं सहकुटुम्बानं पशुपनिलगोत्रस्य शिवप्रसाद स्वाधीन सौरदेवन सुब्रह्मण्य वेंकटरमणं सहकुटुम्बानं भारतगोत्रस्य पनिरानं शेषानंद वेंकट श्रीकांतं सहकुटुम्बं जगदाभरणगोत्रस्य वेंकटरमणमूर्ति वेंकटरमणमूर्तिनाम्निस्य फलपुरनाम्निस्य सहकुटुम्बानं यंगमहाराजगोत्रस्य विनोदनाम्निस्य अनितानाम्निस्य सहकुटुम्बानं
कौंडिन्यगोत्रस्य कनकराजुनाम्यस्य सीतानाम्यस्य ऋत्विक्नं सायरक्षितानं सहकुटुम्बानां कौंडिन्यगोत्रस्य पारिजातनाम्यस्य वेङ्कटेश्वरनाम्यस्य मञ्जुलानाम्यस्य लक्ष्मीप्रसन्नानं सहकुटुम्बानां पैडिपालगोत्रस्य महेश्वररावनाम्यस्य लक्ष्मीप्रसन्न चरञ्जनं ज्ञानतीर्थं सहकुटुम्बानां रेड्डगोत्रस्य नवीनरेड्डनाम्यस्य स्वप्नरेड्डं धनुन् दशरथरेड्डं सहकुटुम्बानां साङ्ख्यानगोत्रस्य रोहितसुगोत्रस्य कुमारभरतं सरितं नागसविचित्रणं सहकुटुम्बं निरुडगोत्रस्य रवीन्द्रनाथरेड्डनाम्यस्य सुभाषनिहारिकरेड्डं च कार्तिकरेड्डनाम्यस्य सहकुटुम्बानां हरितसुगोत्रस्य कामेश्वररावनाम्यस्य सुब्बलक्ष्मणं रघुरानं सहकुटुम्बानां मिथुनकुलगोत्रस्य गान्धीनाम्यस्य नीतुनाम्यस्य विजयश्रीनं सहकुटुम्बानां नागरगोत्रस्य श्रीनिवासमूर्तिनाम्यस्य श्रीजाह्नवीनाम्यस्य साई सौम्यश्रीनाम्यस्य हर्षिता श्रीधनं सहकुटुम्बं सूर्यकुलगोत्रस्य भक्षराजेन्द्रनाम्यस्य श्रेयकानाम्यस्य शिवनामक्षेत्रं श्रुतिनन्त बालादिप्रसन्न कलावतनं सहकुटुम्बं नलिन्यगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्यस्य वाणीनाम्यस्य श्रीधन्वर्मानाम्यस्य लक्ष्मीश्रुतिनाम्यस्य अयन्नाम्यस्य ऋषीणां सहकुटुम्बं वसिष्ठगोत्रस्य वेङ्कटसोमराजनाम्यस्य शिल्पानाम्यस्य दियानाम्यस्य अर्जुनं सहकुटुम्बं पशुपतिगोत्रस्य अन्देमुद्राजनाम्यस्य मौर्यनाम्यस्य विदेश्वरं सहकुटुम्बं पालकगोत्रस्य विनायकरावनाम्यस्य सहकुटुम्बानां रेणोलगोत्रस्य अश्विनरेड्डनाम्यस्य स्वातिनाम्यस्य टीनानाम्यस्य रेयानं सहकुटुम्बं पालफलगोत्रस्य वेङ्कटरमणारेड्डनाम्यस्य श्रीदेवीनाम्यस्य साईमनसनं साईमनोहरनं सहकुटुम्बं मदनकुलगोत्रस्य तेजानाम्यस्य सौम्यनं सहकुटुम्बं भारद्वाजगोत्रस्य मणिकर्णं शेषुनाम्यस्य वेङ्कटश्रीकान्तनं सहकुटुम्बं गौतमगोत्रस्य वनिकुमारनाम्यस्य ओजनीनाम्यस्य वेङ्कटनागरिकेशं सहकुटुम्बानां कश्यपगोत्रस्य मुकेशेसिंगं सूर्यनं विराजनम् अभिषेकं सहकुटुम्बं भाद्रसगोत्रस्य रामानुजगोत्रस्य सन्दीपनाम्यस्य श्रावणनन्तरयान्तैनं सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररावनाम्यस्य सत्यवतीनाम्यस्य लोकेशनाम्यस्य नन्दितानाम्यस्य गुरुचरणनाम्यस्य मिहिरानाम्यस्य किशोरनाम्यस्य श्रीलतानाम्यस्य निखिलानाम्यस्य निकितानाम्यस्य नीतुनाम्यस्य गान्धीनाम्यस्य निधेश्रीणं सहकुटुम्बानां मात्रेयगोत्रस्य सूर्यनारायणमूर्तिनाम्यस्य गणश्रीणं सहकुटुम्बानां भारद्वाजगोत्रस्य दत्तुसरमानसविनायकं सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारं शारदानाम्यस्य हरीशनाम्यस्य विक्टोरियानं दियानं स्निग्धानं सहकुटुम्बानां भारद्वाजगोत्रस्य रतनपालनाम्यस्य संध्याराणीनाम्यस्य ऐश्वर्यानाम्यस्य हर्षितानाम्यस्य कार्तिकेयराजनं सहकुटुम्बं जगदग्निगोत्रस्य शङ्कररावनाम्यस्य शोभारां शिवकुमारः अधिकारिं गायत्रीं महेशप्रियानं सहकुटुम्बानां कौंडिन्यगोत्रस्य जयराम गौरनाम्यस्य रानीनं शरणकुमार निकितां हर्षवर्धनं सहकुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसादरेड्डनाम्यस्य ज्योतिनानिधेन्द्रवंशविलिङ्गप्रसादरेड्डं लक्ष्मीनां सहकुटुम्बानां रुद्रामगोत्रस्य जयकुमाररां दत्तादेवीनां सारुद्राणां आर्यनां सहकुटुम्बानां विमानगोत्रस्य कोटेश्वरनाम्यस्य शेषकुमारीनाम्यस्य वेङ्कटसाईनाम्यस्य हर्षितानां सहकुटुम्बं गायत्रीगोत्रस्य संध्यारण्यं रवीनां भास्करं सहकुटुम्बानां कौंडिन्यगोत्रस्य लक्ष्मीनाम्यस्य राजेश्वरनाम्यस्य हर्षवर्धनगौरं सहकुटुम्बानां कुमारगोत्रस्य अक्षतरेड्डनाम्यस्य पद्मनाम्यस्य राजेशेड्डनाम्यस्य नम्रतानां सहकुटुम्बानां नागेन्द्रमहाश्वरस्य रञ्जितकुमारनाम्यस्य मनीषां रेणुकानां धीर्णां ध्रुवणां गौतमकुमारं सहकुटुम्बानां गौतमगोत्रस्य मणिकुमारं सौजन्यनाम्यस्य वेङ्कटनागरिकेशं सहकुटुम्बं सूर्यकुलगोत्रस्य राजेन्द्रनाथ सुरेकराम्यस्य शिवरामकृष्णप्रसन्नश्रुतिनाथ बालाजीप्रसादनं कलावतनं सहकुटुम्बं नलिनीगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्यस्य वाणीनाम्यस्य सजन्मरमानाम्यस्य लक्ष्मीश्रुतिनां अयर्नं ऋषीणं सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसौन्दर्य शिल्पानां दियाम् अर्जुनं सहकुटुम्बानां श्रीकुलगोत्रस्य जगन्मोहनरावनाम्यस्य ब्राह्मणं साईमान्यनं भारतनं सहकुटुम्बं राजनाथगोत्रस्य श्रीकल्याणनाम्यस्य सुधाराणीनं श्रीवैष्णवनं सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसन्न सुब्रह्मण्य यशवन्तवेङ्कटसाईकुमारं चान्द गौरीप्रियाणं सहकुटुम्बानां
वर्णसगोत्रस्य अग्निमित्रश्चित्रं महाराष्ट्रं ज्ञानेश्वरं रत्नमालं सहगमनं परिगोत्रस्य अरुणकुमारं भविजनं गुणार्जनं गुणवर्धनं सहगमनं परिगोत्रस्य अनिलकुमारस्य सत्यसप्रणसदीक्षणं वञ्चकं नन्दकरणं सहगमनं कौण्डिन्यवर्गस्य श्रीनिवासः कृष्णकुमार ऋषिकेशः श्रीलक्ष्मणवीरं च अभिकीर्णं सहकुटुम्बं वैचट्टवर्गस्य वेङ्कटेश्वरनाम्नस्य लक्ष्मीनाम्नस्य वेङ्कटसाई चैतन्यनाम्नस्य सहकुटुम्बानां वेदगोत्रस्य कुमारबाबुनाम्नस्य प्रशान्तिनाम्नस्य यजुर्वेदकुमारनाम्नस्य वेङ्कटरमणानाम्नस्य आनन्दमानं सहकुटुम्बानां वेणुगोत्रस्य माधवनं सहकुटुम्बानां मातृगोत्रस्य वेङ्कटगोपालकृष्णमित्रसत्यवानसुन्दरनाम्नस्य बसवेश्वरगोत्रस्य रमेशकुमारनाम्नस्य सुवर्णनाम्नस्य कार्तिकनं सहकुटुम्बं जमेन्द्रगोत्रस्य कृष्णयनाम्नस्य निर्मलानाम्नस्य शिवायनं सहकुटुम्बं मातृगोत्रस्य आदित्यनाथ निहारिकानं सहकुटुम्बं जयगोत्रगोत्रस्य श्रीधररेड्डाम्नस्य प्रसन्नलक्ष्मीनाम्नस्य संतोषरेड्डाम्नस्य जयेशरेड्डं सहकुटुम्बं कौशिकगोत्रस्य अलोककुमारं संगीतकुमारनाम्नस्य हिमानीनाम्नस्य द्रियांशुनं सहकुटुम्बानां पालपरगोत्रस्य महेन्द्ररेड्डाम्नस्य गीतानाम्नस्य ऋषिकरेड्डं सहकुटुम्बानां शिवगोत्रस्य शंकरराजनाम्नस्य जयदानां ओंकारराज शिवाननं सहकुटुम्बानां मातृगोत्रस्य उपनयनगोत्रस्य राजेन्द्रनाम्नस्य महेशनाम्नस्य ओंकारनाम्नस्य अर्चनं सहकुटुम्बानां श्री भगवताप्रिय भगवतीतीर्थं राजसंध्याञ्जलि देवी पोषमदेवता पूजान्तकरिष्ये ओं ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये नारायणमूर्तिं श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं नक्षत्रमर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पुष्पं समर्पयामि यज्ञोपवीतार्थं अक्षतां समर्पयामि अलङ्करणार्थं पुष्पं समर्पयामि श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ओं प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः विभूते नमः सुरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुजय नमः स्वाहाय नमः सुधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय नमः विवाहाय नमः नित्य नमः दीप्ताय नमः वसुदाय नमः वसुदाय नमः बलाय नमः कान्ताय नमः कामाक्षय नमः लोकशोकविनाशिन्याय नमः धर्मण्याय नमः कर्णाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षय नमः पद्मसुन्दर्याय नमः पद्मोद्भवाय नमः पद्ममुख्याय नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्याय नमः पद्मन्याय नमः पद्मकन्याय नमः वन्यगन्धाय नमः सप्तशताय चन्द्राय चन्द्राय चन्द्रसहस्राय नमः चतुर्भुजाय नमः इन्द्राय नमः इन्द्रश्रीधराय नमः आकाशाय नमः भूषेण शिवाय नमः शिवभक्त्यै नमः सत्यै नमः विमलाय नमः विश्वरण्ये नमः दारिकाय नमः दिव्यसिंहाय नमः श्रिये नमः भास्कर्ये नमः त्रिगुणवरारोहिण्ये अस्मिन् वसुन्धरमुदाराङ्गाय नमः हरिण्ये नमः धनधान्यगत्ये नमः सुन्दर्ये नमः स्नेहसौम्य प्रवेशमय तानन्दवारश्व वसुतमेनन्य प्रायतुतनि जयामङ्गला देवी नमः विष्णुवाक्यस्त्रिं नारायणसमाश्रिताय नमः दारिद्र्य वृन्दिने सर्वभद्रावाय नमः महाकाल्ये नमः ब्रह्मविष्णुवात्मिकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्याय नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् धूपमाग्रापयामि साक्षात् देवदर्श नैवेद्यम् ओं भूर्भुवस्सुः पदप्रचाल्यं शुद्ध आसनेनोप्यं ताम्बूलादं अक्षतामर्प्यं कर्पूरनीराजनम् समर्पयामि ओम मंत्रपुष्पम ओम राजाधिराजाय प्रसन्न धाहिने नमो वयं वै शरणाय प्रमहे समेत
कामेश्वरो वैति श्रवणवीराय शृणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिशोत्वं यज्ञस्वं वषट्कारस्वमिन्द्रस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापति ताप आपोज्योतिरसमृतं ब्रह्मपूर्वस्वरूप निदानस्वरूपविद्यानाम् ईश्वरस्वरूपभूतानां ब्रह्माधिपति ब्रह्म ब्रह्मा शिवो मे असुरता शिवं सुवर्ण विद्या मंत्रपत्नी नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजा नैवेद्य मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजमयादेवी परिपूर्णं रस्तमन्यां यावाहनादि षोडशोपचार पूजां समर्पयामि।